स्तवम् ईश्वरादिब्रह्मणां ब्रह्मणस्पदाम् आनशृण्वन्नोजविश्वेददातनम् प्रणो देवे तस्मदेवाजैर्वाजिनीपतिम् हेनामप्रियपदो गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीमन्महागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ आजन्मप्राणायामं देवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। अश्ववृक्षाय ॐ गोविन्दाय नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ श्रीकेशवनाभाय नमः। ॐ दामोदराय नमः। नमः। ॐ प्रद्युम्नाय नमः। ॐ रुद्रोत्तमरोषणाय नमः। ॐ उदानाय नमः। हरये नमः। श्रीकृष्णाय विष्णुब्रह्मणे नमो नमः। शन्तो भूतविषण्वारकाये देवं गायत्री ओं ओं गोहां सुहां माहां ग्रहां ओं तथां मृत्युं वसुदेयं भर्गोदि वसुदेयं रसं रमं महोद्भवस्वरं स्वाभ्यां शुभेशं मुहूर्तेम् अद्य दिव्यां भवद्विपादवर्षे विरोधं भागे शिशिरसर्वे कृष्णागोदामस्य व्यापारं देवताभ्यां मनः अस्मृतमानयावारिदान् रामायणसस्रें रोजिनामोत्तरे उत्तरायणे बालनामाश्रियां अष्टम्यावासरे गुरुवासरे लक्ष्मीवासरे गुरुदक्षिणायोगेश्वरणायां विद्युन्मानस्रोतस्याम् श्रीमानस्रोतस्य भारतगोत्रस्य उत्तराषाढनक्षत्रे लक्ष्मी श्रीमन्ति शीलस्रोतस्य शतविशान्त्य ससन्तानयोगस्य चतुर्विधपुरुषार्थैर्जतं राजद्वारे राजमार्गे उद्योगद्वारे उद्योगमार्गे व्यापारद्वारे व्यापारमार्गे सर्वदा उद्योगद्वारान् अस्य जन्मानस्य जन्मनक्षत्राणां नामराक्षसात् अरिष्टस्थानस्य एकद्वारमास्य विदेशस्थितकरप्रभुत्वप्रान्तीयप्रतिकङ्गनिवाद्वारान् अस्य जन्मानस्य नूतनं व्यापारं प्रारम्भयोग्यद्वारमानस्य सङ्गतलक्ष्यनामत्वेन सर्वरसकार्यद्वारस्य महादेवता सम्पूर्णां सर्वाभिषेकं सम्पूर्णाम् अनुग्रहसाहित्यं श्री भवानी देवता शुक्लं अष्टम्यां श्री भैरव भैरवी देवता मूलमन्त्रमाख्यलक्ष्मणम् आदौ निर्विघ्नेन पूजां करिष्ये तदङ्गत्वेन मूले तत्र ब्रह्ममध्यमात्माश्वरां उक्षौत्राकरास्त्रदीपापन्तराम् आरोग्येतो युगे स्वाమి कुर्वणाम् अङ्गे क्षेदा सर्वेषां समासिताम् आगच्छेते तावतीं पवित्रतें उद्गैरिकीं शुद्धतेम् ॐ आपो वै पूर्वं विश्वा भूतानि प्राणापापप्राणापापं सम्राटा पाविराणा स्मराणा विश्वा भूत्वा देवता भूत्वा गङ्गे चे मुने कृष्णे गोदावस्वतीं नर्मदेषु कावेरी जले सुन्दरीकरोम् आर्यान् पूजाकर्मास्यां गुरुदक्षकार्यकर्षोदयेन पूजा प्रोक्षां देवं प्रोक्षां आत्मं प्रोक्षां श्रीमन्महान्ताभ्योर्वहं ॐ गणानां त्वामेकं स्वसन्देशराजं मनां ब्रह्मसुतान् श्रीमन्महान्ताभ्यामि आहुत्यामि। पादयोः पद्मभ्यामि अस्मभ्यं मुखे समर्पयामि औपचारिक स्नानं क्रियामि स्नानां समर्पयामि। ॐ पूयमानवीरापुष्पमान् श्रीमन्महितां स्थापयामि यज्ञोपितार्थे समर्पयामि गन्धद्वारान् तादृशां च पुष्पान् ईश्वरीं सर्वभूतानां प्रेयस्यं श्रीमन्मृतां श्रीगन्धान् धारयामि गन्धस्योपरमकरणार्थे समर्पयामि अथ पुष्पाक्षरेश पूजयामि। ॐ शिवाय नमः, ॐ एकदन्ताय नमः, ॐ कपिलाय नमः, ॐ हिरण्यकाय नमः, ॐ लम्बोदराय नमः, ॐ विकटाय नमः, ॐ विघ्नराजाय नमः, ॐ गणाधिपाय नमः, ॐ धूमकेतवे नमः, ॐ गणाध्यक्षाय नमः, ॐ बालचन्द्राय नमः, ॐ गजाननाय नमः, ॐ वक्रतुण्डाय नमः, ॐ शूर्पकर्णाय नमः, ॐ हेरम्बाय नमः, ॐ स्कन्दपूर्वजाय नमः, ॐ सर्वसिद्धिदानकुमारगणं श्रीमन्महागणाधिपतये नमः। नानाविधपुष्पासूपयामि धूपमाग्रापयामि। ॐ वनस्पतिभ्यो नानागन्धेक्षमिदम् आग्रेयसुदेवानां धूपोऽयं प्रियतं श्रीमन्महागणाधिपतये नमः। धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धामर्पयामि नैवेद्यं ददाति। ॐ भूर्भुवस्वः भर्गो धियो उपद्यामि निवेदयामि हस्तप्रक्षालयामि पादप्रक्षालयामि ताम्बूलार्पयामि ताम्बूलमार्पयामि अधमङ्गलनीराजनं दर्शयामि नीराजनयादत्तं श्रीमन्महागणाधिपतये नमः। आनन्दकर्पूरमङ्गलनीराजनं दर्शयामि नीराजनानन्तरं शुद्धारोग्यां धारयामि करोमि। हर नमः पार्वती पुत्रां श्रीमन्महागणाधिपतये नमः। ॐ तत्पुरुषाय वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ नमो राधपतये नमो गणपतये नमः क्रोधये नमः श्रेयस्त्रम्बोदराय दन्ताभ्युनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीमन्महागणाधिपतये नमः। मन्त्रपुष्पाणि नमस्कारं क्रियामि आत्मप्रदक्षिणं समर्पयामि पुनः पूजां करिष्ये पूजयामि चतुर्माजां पूजयामि यस्य सत्यादिनामोऽप्य पूजाक्रियादि योनि सम्पूर्णं याति सत्यं वृद्धं मन्त्रहेण क्रियादीन भक्तिरेण गणाधिपान् यत्पोदं या देवां दया देवा परिपूर्णवसुदेवतां एतत्फलं गणेशार्पणं श्रीभवन्तो भवन्ति स्मानस्यां महादेवं पुत्रादित्यस्तुवन्तो भवन्तो श्रीमन्महागणाधिपतये हरि ओम। ओम विभक्तगुणपंसदोत्सोऽभितङ्कमानुत्तरीषुताम्बरं विशारडोलां भुजलोचनप्रियं लक्ष्मीनृसिंहस्वामिनाथं नमामि नित्यम्। ॐ श्री लक्ष्मी नृसिंहब्रह्मणे नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ नृसिंहाय नमः। ॐ महादेवाय नमः। ॐ सर्वजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वात्मदाय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरे नमः। ॐ गोदाहराय नमः। ॐ चैतन्ये नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चानाय नमः। ॐ परब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ जगन्मुखाय नमः। ॐ महाद्वारिणे नमः। ॐ महाप्रभवे नमः। ॐ त्रिराक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्षाय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्राय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोटने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकेशुसे नमः। ॐ दैत्यदानमन्दिराय नमः। ॐ बलभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्राय नमः। ॐ कराळाय नमः। ॐ विकराळाय नमः। ॐ सर्वजप्रदाय नमः। ॐ शिशुमाराय नमः। ॐ लोकात्मे नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ द्वये नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ रोक्षाय नमः। ॐ अक्षराय नमः। ॐ शराय नमः। ॐ शर्वाय नमः। ॐ हनुमाने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ नगास्राय नमः। ॐ नगास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रभावे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिदायकाय नमः। ॐ वज्रधनुषाय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ वरदपाय नमः। ॐ सर्वमन्त्ररूपाय नमः। सिद्धाय नमः ओम सर्वतंत्रात्मकाय नमः ओम व्यक्ताय नमः ओम सुव्यक्ताय नमः ओम भक्तवत्सलाय नमः ओम वैशाखपुत्रपुत्रोत्तराय नमः ओम शरणागतवत्सलाय नमः ओम तारकैते नमः ओम पुण्यात्मने नमः ओम महात्मने नमः ओम शतविक्रमाय नमः ओम वेदप्रभुज्ञाय नमः ओम भगवते नमः ओम परमेश्वराय नमः ओम श्रीवत्सांकाय नमः ओम श्रीनिवासाय नमः ओम जगद्व्यापिने नमः ओम जगन्मयाय नमः ओम जगत्पालाय नमः ओम जगन्नाथाय नमः ओम महाकाय नमः ओम द्रौपदे नमः ओम परमात्मने नमः ओम परज्योतिषे नमः ओम निर्गुणाय नमः ओम दुर्गेशाय नमः ओम परतत्वाय नमः ओम परस्मैदाम्ने नमः ओम सच्चिदानंदाय नमः ओम लक्ष्मीनृसिंहाय नमः ओम सर्वात्मने नमः ओम धीराय नमः ओम प्रह्लादबालकाय नमः ओम श्री लक्ष्मी नृसिंह ब्रह्मणे नमः पुष्पा पूजयामि। ओम श्री महालक्ष्मी देवताभ्यो नमः ध्यायामि श्री महालक्ष्मी देवताभ्यो नमः ध्यानोक्त्यां श्री महालक्ष्मी देवताभ्यो वायामि श्री महालक्ष्मी देवताभ्यो सुवर्णप्रियं श्री महालक्ष्मी देवताभ्यो पादयोः पादुक्रियामि श्री महालक्ष्मी देवताभ्यो सुप्रियामि मुखे नव्यं औपचारिक समर्पयामि। ओम आपविद्वान् महेरणायक्षे यो विष्णोदरं तस्य वै तेनहं विषदिमातरं तस्मात् शिक्षाविदापोदातनं श्री महालक्ष्मी देवताभ्यो सुप्रियामि अधक्षीणक्रियामि। ओम अप्राप्याय स्वसमे देवसुपुष्यन्तं भवावसिते श्री महालक्ष्मी देवताभ्यो नमः। श्री महालक्ष्मी देवताभ्यो नमः क्षीरेण स्नपयामि। ओम अथवातु श्री भगवता श्री महालक्ष्मी देवताभ्यो स्नपयामि। ओम स्वादुपोषणे श्री महालक्ष्मी देवताभ्यो नमः षट्। ओम हिरण्यवर्णां हरणें सुमस्यां चन्द्राक्षीगर्भगोमावहं वाममातवेदक्षेमगामिनीं यस्यां हिरण्येकामश्वं पुषाणं अश्वपूर्वां पद्यां स्नानप्रबोधिनीं श्रियं देवप्रवेशेनादिक्षदां तां प्रागारामार्गां दन्ते दत्तालक्ष्यन्ते पद्मे सदां वर्णां तां गोपकेश्रियं चन्द्रां प्रभासां ईशा कुरुन्ते श्रियं लोके दृष्टां दारां तां पद्मिनीं शरणमहं भवते लक्ष्मीं शरणं आदित्यवर्णे तपसोदजातो वनस्पतिसर्वक्षोदविवरं तस्य वन्तुमायान्तराया शिवाय लक्ष्मीं उपैक्तमां देवसकर्तेतिसमन्यासरं प्रादुर्भूतोऽष्टराष्ट्रे स्मृतिर्मुखिन्तार्मे सत्यभाषावरान्तेष्टां लक्ष्मीर्नाशयाम्यहम् अभोधनसमृद्धिं च सर्वान् नन्दद्वारां प्रादृशां पुरुषां लक्ष्मीं ईश्वरेयं सर्वभूतानां तां रूपे श्री एर्मे पततं अलक्ष्मी एर्मे नशतं मनसक्ताममाबोधिं वाचसदृशीं वशो नागुपमन्दस्यामि यस्येस्यतामिशरं दत्तमेन प्रजाभूतमयि सम्भवघटनां श्रियं वासे मे कुले मातरं आपस्सजन्तु जिज्ञानिकेतु मे कुले विसदेवीं मातरं श्रियं वासे मे कुले आर्द्रां कर्णेन निवारणीं सूर्यां लक्ष्मीं जातमावहन् आर्द्रां कर्णेन इन्द्रां क्रीं चन्द्रां लक्ष्मीं जातमावहन् वाममहदभेदलक्ष्मीं ग्रामिणीं यस्यां हिरण्यं भगवतङ्गावो राष्ट्रोऽश्वान् यस्य तौभोत्वादिदातुं श्रियपञ्चैकामसदिवेदम् आनन्दकदमस्यैव इति ऋषयस्ते ते पुत्रा स्वयं ते देवतरं पद्माने पद्मवो पद्माक्षे भवेन् त्वम्माहां चतुष्पद्माक्षीं रोचन्वाम्यहम् अश्वदायि च गोदायि तदैमादने धनयोगदां देवीं प्रवकामर्थिदयें पुत्रपौत्रधनन्धान्यं सुष्वादङ्गोरदं प्रजानां भूसमादाश्वन्तं करोत्मान् चन्द्रावान् सूर्यावान् प्रेमेश्वरें चन्द्रसूर्यार्थवान् श्रीमहाविश्वासरें धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुं धनमिन्द्रो बृहस्पतिर्धनधनमश्वदें वैनदेव सोमं विपुसोमं विपादपुत्रं सोमं धनस्वामिनो मिथुं तदा सोमिनीं न क्रोधो न तमाश्चर्यं लोभो न स्वापतिं भवन्तु पुण्यानां भक्तानां श्रीसूक्तं च सदां वर्षं सुते विभावदिवो प्रसिद्धं रोहन्तु सर्वबीजान्यव ब्रह्मज्योतिः पद्मप्रिये पद्मविद्मास्ये पद्मादे पुनायदाक्षीं विश्वप्रिये विष्णुनामकोटित्वादभूमिसन्ध्यस्यां यासा पद्मासनस्तां विपुलगणिति मधुभद्रायदाक्षीं गम्भीरावर्तनाभेस्तनप्रणदाटुप्रवस्वतर्यां लक्ष्मीदिव्येन्द्रे स्नाप्तेयं कुम्भैः नित्यं सा पद्मा सर्ववाङ्गयुक्तां लक्ष्मीं क्षीरसमुद्रराजनयां श्रीरङ्गरामेश्वरीं। दासीभूतसमस्तदेवनितां दुर्वेगदीपाङ्कुरां श्रीमन्मन्दरटाक्षरभैरव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां देवपूजप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीं जयलक्ष्मीपुस्तकीं श्रीलक्ष्मीं लक्ष्मीस्यासन्नां कुर्वदां परां कुशोभग्राणीं बालाकवरद्वाग्नेत्रां देवं पालुमीश्वरेतां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। सत्त्ववितावनापुरान्तोयत्रधीरामसावनप्रदां अत्राशकायस्य ज्ञानज्ञानैते सुविधात्माजीं गौरीं मायसङ्कण्ठेकवती अष्टापन्नसहस्राक्षरमेवं महादेव्ये विद्महे विष्णुपते देवहिं तन्नो लक्ष्मीज्योतिराधातुं श्रीमहालक्ष्मीदेवताधनुक्षीं क्रियामि। तदनन्तरं शुद्धोदकनं क्रियामि। शुद्धानन्तरं शुद्ध आसनं क्रियामि। ॐ वस्त्राशान्तिका पूयमान इन्द्रावतिरण्याः श्रीमहालक्ष्मीदेवतां क्रियामि। आहुपीदार्थक्रियामि। गन्धद्वारां द्वादशां ईश्वरेकं सर्वभूतप्रियस्यं श्रीमहालक्ष्मीदेवतां श्रीगन्धान् गन्धस्योपन्नाक्रियामि। ॐ हरिद्राजज्ञानितदेविकजलदायकं श्रीमहालक्ष्मीदेवताभ्यो नमः। हरिद्रां क्रियामि। कुङ्कुमं शोभयन्तीं सर्वदा मङ्गलप्रदं श्रीमहालक्ष्मीदेवताभ्यो नमः। कुङ्कुमजिले समर्पयामि नमः। हरपुष्पाक्षं क्रियामि। ॐ शान्ताकारपुरुषेण पद्मनाभपुरेशं विश्वाकारं सम्यकपद्मं शुभाङ्गं लक्ष्मीकान्तं वन्दे विष्णुलोकैकनाथं श्रीमहालक्ष्मीदेवताभ्यो नमः। ॐ श्रीं क्लीं श्रीं कमले कमलालये श्रीलक्ष्मीदासीं क्लीं श्रीमहालक्ष्मी नमः। ॐ गौर्ये नमः। ॐ गुरुभ्ये नमः। ॐ विद्याय नमः। ॐ सर्वभूतहितप्रदाय नमः। ॐ श्रद्धाय नमः। ॐ भोक्त्ये नमः। ॐ सुरभ्ये नमः। ॐ परमात्माय नमः। ॐ वाचे नमः। ॐ पद्माय नमः। ॐ पद्माय नमः। ॐ शुचे नमः। ॐ स्वाहाय नमः। ॐ स्वधाय नमः। ॐ धन्याय नमः। ॐ हिरण्ये नमः। ॐ लक्ष्मी नमः। ॐ नित्यपुष्पाय नमः। ॐ विभावर्ये नमः। ॐ आदित्ये नमः। ॐ दित्ये नमः। ॐ दीप्ताय नमः। ॐ वसुधाय नमः। ॐ वसुधारिण्ये नमः। ॐ कमलाय नमः। ॐ कान्ताय नमः। ॐ कामाक्षे नमः। ॐ क्रोधसम्भवाय नमः। ॐ अनुप्रदाय नमः। ॐ बुद्धये नमः। ॐ मनकाय नमः। ॐ हरिवल्लभाय नमः। ॐ अशोकाय नमः। ॐ अमृताय नमः। ॐ दीप्ताय नमः। ॐ लोकशोकविनाशिने नमः। ॐ कन्नडियाय नमः। ॐ करुणाय नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियाय नमः। ॐ पद्महस्ताय नमः। ॐ पद्माक्षे नमः। ॐ पद्मसुन्दर्ये नमः। ॐ पद्मोद्भवाय नमः। ॐ पद्ममुखे नमः। ॐ पद्मनाभप्रियाय नमः। ॐ रमाय नमः। ॐ पद्मनाथाय नमः। ॐ देव्यै नमः। ॐ पद्मिन्ये नमः। ॐ पद्मगन्धिन्ये नमः। ॐ पुण्यगन्धाय नमः। ॐ सुप्रसन्नाय नमः। ॐ प्रसादप्रियाय नमः। ॐ प्रभाय नमः। ॐ चन्द्रवदनाय नमः। ॐ चन्द्राय नमः। ॐ चन्द्रसहोदर्ये नमः। ॐ चतुर्भुजाय नमः। ॐ चन्द्ररूपाय नमः। ॐ इन्दिराय नमः। ॐ इन्दुशेखराय नमः। ॐ महाकायिन्ये नमः। ॐ पुष्टे नमः। ॐ शिवाय नमः। ॐ शिवशक्त्यै नमः। ॐ सत्ये नमः। ॐ विमलाय नमः। ॐ विष्णुजनन्ये नमः। ॐ दारिद्र्यनाशिन्ये नमः। ॐ प्रीतिपुष्करण्ये नमः। ॐ शान्ताय नमः। ॐ शुक्लमार्याम्बराय नमः। ॐ शिवे नमः। ॐ भास्कर्ये नमः। ॐ ब्रह्मण्याय नमः। ॐ वरारोहाय नमः। ॐ सुप्रदाय नमः। ॐ शुभाय नमः। ॐ हिरण्यप्राकाराय नमः। ॐ समुद्रयाय नमः। ॐ जयाय नमः। ॐ मङ्गलादेव्यै नमः। ॐ विष्णुवत्सस्याय नमः। ॐ विष्णुपतये नमः। ॐ प्रसन्नाक्षे नमः। ॐ नारायणसमासदाय नमः। ॐ दारिद्र्यदोषिणे नमः। ॐ देव्यै नमः। ॐ सर्वोपद्रवकारिणे नमः। ॐ नवदुर्गाय नमः। ॐ महाकार्ये नमः। ॐ ब्रह्मविष्णुशिवात्मिकाय नमः। ॐ त्रिकारणसम्पन्नाय नमः। ॐ भुवनेश्वरस्य महालक्ष्मीदेवताभ्यो परिमलपत्रपुष्पाक्षयामि। ॐ रामाय रामभद्राय रामचन्द्राय विदसे रघुनाथाय सीताया पदे नमः। आपदां भक्तां पदां लोकाभिराम श्रीराम भूयो भूम्यं। ॐ श्रीं राम राम रामाय नमः। ॐ रामभद्राय नमः। ॐ रामचन्द्राय नमः। ॐ शाश्वताय नमः। ॐ राजीवलोचनाय नमः। ॐ श्रीमते नमः। ॐ राजेन्द्राय नमः। ॐ रघुपुङ्गवाय नमः। ॐ जानकीवल्लभाय नमः। ॐ ज्येष्ठाय नमः। ॐ जितामित्राय नमः। ॐ जनार्दनाय नमः। ॐ विश्वामित्रप्रियाय नमः। ॐ दान्ताय नमः। ॐ शरणप्राप्ताय नमः। ॐ वायुपुत्राय नमः। ॐ वाग्ने नमः। ॐ सत्यवादे नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यप्रदाय नमः। ॐ प्रदाय नमः। ॐ सदानन्दाय नमः। ओम कौशल्याय नमः ओम रघुवंशे नमः ओम विरासपंडिताय नमः ओम विश्वमित्राय नमः ओम हरबोधनाय नमः ओम शुक्राय नमः ओम दशग्री विश्वाय नमः ओम लोकराय नमः ओम भटकांतकाय नमः ओम वेदांतकाराय नमः ओम वेदात्मने नमः ओम लोकश्रेष्ठाय नमः ओम दूषिताय नमः ओम त्रिमूर्तये नमः ओम त्रिगुणात्मकाय नमः ओम त्रिविक्रमाय नमः ओम लोकात्माय नमः ओम पुंजात्रिकीर्तनाय नमः ओम लोकरक्षकाय नमः ओम धन्विने नमः ओम दण्डकान्यवर्तनाय नमः ओम महाजयनाय नमः ओम पितृवक्ताय नमः ओम वरप्रदाय नमः ओम जितेन्द्रियाय नमः ओम जितक्रोधाय नमः ओम जितामित्राय नमः ओम जगद्गुरवे नमः ओम वृक्षवासङ्गाय नमः ओम चित्रभुवनवासाय नमः ओम जयेन्द्रप्रवरदाय नमः ओम सुमितावसेवदाय नमः ओम सर्वदैवाय देवाय नमः ओम बुधवारजीवनाय नमः ओम माया माचरते नमः ओम महादेवाय नमः ओम महाभुजाय नमः ओम सर्वदेवताय नमः ओम सौम्याय नमः ओम ब्रह्मण्याय नमः ओम विक्रमस्याय नमः ओम महायोगिने नमः ओम महोदराय नमः ओम सुग्रीवे सिद्धराजदाय नमः ओम सविताय नमः ओम सर्वाविनाशाय नमः ओम आदिपुरुषाय नमः ओम परमपुरुषाय नमः ओम महापुरुषाय नमः ओम पुण्योदयाय नमः ओम दयाधाराय नमः ओम पुराणपुरुषोत्तमाय नमः ओम सुलोकाय नमः ओम विद्वाषाय नमः ओम पुरोवाषाय नमः ओम राघवाय नमः ओम आनंद गुरुगंभीराय नमः ओम धीरोदात्त गुणोत्तमाय नमः ओम मायं तत्राय नमः ओम महादेवाय नमः ओम श्रीदेवाय नमः ओम जितवाय नमः ओम सत्यत्वाय नमः ओम हरे नमः ओम श्यामांगाय नमः ओम सुंदराय नमः ओम शूराय नमः ओम वेदवादाय नमः ओम रौद्राय नमः ओम सर्वयज्ञाय नमः यज्ञे नमः ओम जरावणविदाय नमः ओम विश्वमित्राय नमः ओम सर्वावताय नमः ओम परमात्मने नमः ओम परब्रह्मणे नमः ओम सच्चिदानंदविग्रहाय नमः ओम परस्परयोग्ये नमः ओम परस्पराय नमः ओम पराकाशाय नमः ओम परात्पराय नमः ओम परेशाय नमः ओम पारणाय नमः ओम पाराय नमः ओम सर्वदेवात्माय नमः ओम परस्परे नमः ओम श्री सीतारामचंद्र परब्रह्मणे नमो नमः। नानापुष्पार्पयामि रूपमाग्रापयामि साक्षात् देवं दर्शयामि लोकदीपालङ्करणं समर्पयामि नैवेद्यं ददाति। ओम महादेवताब्रह्मं कंठशर्करां गुणोपेतं मदोमिश्रित क्षीर निवेदयं ओम स्वाहा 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 निवेदयामि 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 हस्तप्रक्षालयामि पादप्रक्षालयामि मुखे ताम्बूलार्पयामि ताम्बूलार्पयामि अथ मङ्गलनीराजनं दर्शयामि। ओम श्रीमद्रमारमणगोविन्दो ओम तत्पुरुषाय नारायण महादेवे विष्णुवते भद्रनखाय आंजनेयज्ञे वायुतन्नो सूर्यापुत्रेण ईशान सर्वविद्यानामेश्वर सर्वभूतानां ब्रह्मात्माशिवोऽयम् अस्माभ्येभ्यः नमस्कर्यामि आत्मप्रक्षोभयामि पुनः पूजादिकरिष्यामि यस्य शुक्राय नामोऽग्रे पूजाक्रियादिषु न्यूनसम्पूर्णमन्त्रेण क्रियाहीन भक्तिहीन परमेश्वरी यत्त्वं या देवी महादेवतार्पयामि एतत्पर परमेश्वर्यार्पणं भवन्तस्मारस्य महालक्ष्मी देवता संपूर्ण अनुग्रह प्रसादिभिरस्ते भवन्तो भूयासन्तो यजमानस्य कामाः। हरिः ओम्। श्री महास्वर्गराजग्रन्थालय शुभगं शुभं शुभगं शुभं शुभगं शुभं सन्ति मानसयमानम्। हरिः ॐ ॐ आत्मप्राणाय ज्ञानमन्दिराय स्वाहा। ॐ नारायणाय स्वाहा माधवाय स्वाहा अस्तोक्षार्यं गोविन्देश्वराय नमः। ॐ सूर्याय नमः त्रिविक्रमाय नमः वामनाय सीतराय नमः। ॐ श्रीकेशपद्मनाभाय नमः दामोदराय नमः। ॐ शङ्करवासुदेवाय नमः प्रद्युम्नाय नमः। ॐ नैरुध्यं प्रलोक्षनाथाय नमः। ॐ लक्ष्मणाय नमः। श्रीविश्वब्रह्मणे नमः। अद्य ब्रह्मस्यां शङ्करविदां दिने दिने श्री भगवान् देवता सम्पूर्णां अर्चनं जयते। ॐ ओंकारबिन्दुसंयुक्तं सिद्ध्यं साङ्गतं मोक्षं तस्मै ओंकाराय नमो नमः। श्री भगवान् इन्द्रदेवताभ्यो नमः। श्री भगवान् इन्द्रदेवताभ्यो नमः। ध्यायामि श्री भगवद्देवताभ्यामि श्री भगवद्देवताभ्यो नमः। सुवर्त्यामि श्री भगवद्देवताभ्यो पादयोः पद्मभ्यामि श्री भगवद्देवताभ्यो स्तुत्यामि मुखेषु स्थापयामि। ॐ अस्य श्रीरुद्राद्यमां तस्याम् अगौरुषेण अनुसन्धनं ससिद्भावेन योगः। ॐ अस्तोत्रागनुष्ठाभ्यामहं ध्यानम्। ॐ आपादं ब्रह्माणवासि ज्योतिर्पुण्यत्वान्तार्थे अस्तोपाब्दविदुद्रान् वागान्तपं ध्याये दीक्षितब्रह्मं ब्रह्माण्डगाते घण्टे कालाकपतस्याधिगोदन्तहस्तां रक्षारुद्राक्षसाम्भवामूर्तिवेदां रुद्रास्य रुद्रसौख्यं। ॐ श्री भवानीदेवताभ्यो नमः। पञ्चामृतयामि। ॐ ऋतुभ्यामि। ॐ आप्याय स्वसमे देवताभ्यो। ॐ ॐ शान्ति शान्ति शान्तिं पञ्चाभ्यामि। ॐ आप्याय स्वसमे भवावसन्तदेशे। ॐ अहं क्षीरेभ्यामि दरिद्रावन्नो सज्जनास्वयामि श्री भगवद्देवताभ्यामि। ॐ स्वादुपुं श्री भगवद्देवताभ्यो नमः। शुक्रं देवीदेवताभ्यामि। ॐ मधुवातर्कायते मधुक्षेत्रं मधुमत्पादश्री भगवद्देवताभ्यो। ॐ स्वादुपुंसिद्धादि भगवद्देवताभ्यो नमः। श्री भगवद्देवताभ्यो नमः। षट्कर्भ्यामि। ॐ नमो भगवते रुद्राय। ॐ नमः नमस्ते रुद्रं नमस्ते ब्रह्मणे बाहुभ्यां ते नमः। यादयिक्षुतमात्मरूपो शिवा शरभ्याय रत्यां हृदयां यादे शिवादनवघोरभवकाशिनीं ज्ञानस्तन्वाजितव्याधिन्तां ज्ञानिशं गिरिजन्तस्य सत्सवें शिवां गिरितदां ब्रह्मां क्षेत्रं शिवेन वसात्वादिशाच्च वदामसि यथा मृतुम् अद्यवजवद्धर्मोदयव्यक्षगं महीवसुधर्वाकाञ्जम्बयं सर्वाकाशरम्यहम् असौ यस्ताम्रो अरुणयुक्तसुमङ्गलम् ये चैमामुद्रावितो दिक्षुश्रिता सहस्रविषं असुप्रनीलदीपो लोहितां सुतैनां गोपतार्यहं सुतैनं विश्वाभूतलष्टव्यातहं नमो श्रीलदीपाय सहस्राक्षाय मेषे अथो ये सत्त्वानन्देभ्यो कर्णमहं ब्रह्मयोरादियोर्जां यद्धातकोपायं असुसहस्राक्षदेशदें विशिर्याणां करुणाभवान् विद्यन्नतोपजनोषयोगणभूताम् अनेशन्नसेवाभिसंगतें याते हेतुर्मेष्मस्ते भगवते यास्मान् विष्णुदक्षिणाभुजां नमस्ते स्वायुधाय नाथाश्रये।